गौरंग जी, अब इतना क्या गड़बड़ेगा? All right, you can see my screen now, right? Yeah. 1 minute. Okay, let me get to the other screen. Okay, I think now recording is going on. Does it show you anything on your screens that recording is happening? No. Nothing, huh? Okay, so let's. Yeah, it shows meeting recording is in progress. There's a red button on the top right. Should be, right? Yeah, I see it. Okay. Okay. If you mouse over it, you'll see it. Okay, I don't see that button on my end, but let's assume it's happening. Okay, Yes. let's start with prayer. Vandana ji. ॐ सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः हरि ओम् श्रीगुरुभ्यो नमः हरि ओम् नमः सर्वेभ्यः पुनरेकवारं. तर्हि अस्माकम् एतावत्पर्यन्तम् आत्मनेपदधातूनां विधिलिङ्ग तस्मात् पूर्वं वयं लोट्लकारविषये पठितवन्तः. लट्लकारविषये च पठितवन्तः, रूपाणि पठितवन्तः. गतकक्षातः आरभ्य विधिलिङ्गलकारस्य अध्ययनम् आरम्भीकृतवन्तः वयं. गतकक्षायां वयं परस्मैपदिधातूनां सम्भावनार्थे विधिलिङ्गलकाररूपाणि कथं भवन्ति इत्यस्य अवलोकनं कृतवन्तः. षोडशोऽध्यायः खलु. तत्रत्य ये अभ्यासाः आसन् तान् गृहपाठरूपेण कुर्मः इति निर्धारितवन्तः. गृहपाठस्य विषये प्रश्नाः सन्ति चेत् चर्चां कुर्मः. सन्ति वा प्रश्नाः? I have a question, not for the homework, but just for the Vidhiling Lakars. So, is it for Bhavishyat Kal? Does it change? विधिलिङ्गलकारः कालस्य विषये नास्ति. Nasti, हाँ. Okay. कालस्य विषये नास्ति. विधिलिङ्गलकारः बहून् भावान् सूचयन्ति इति चिन्तयितुं शक्नुमः. यथा विधिः, आमन्त्रण, निमन्त्रण इत्यादयः भावान् सूचयन्ति इति. प्रायः तस्य भविष्यत्कालस्य विषये एव उपयोगः भवति इति सत्यं. यथा उदाहरणार्थं गतकक्षायां चिन्तां मा कुरु इति अध्यायः आसीत् प्रायः. तत्र कश्चन दम्पती तौ चर्चां कृतवन्तौ खलु, श्वः किं किं करणीयम् इत्यस्मिन् विषये. तर्हि तत्र विधिलिङ्गस्य प्रयोगः अभवत् सम्भावनार्थे. किन्तु भविष्यत्कालस्य विषये नास्ति. भविष्यत्कालस्य विषये लृट् लकार, लृट् करिष्यति, भविष्यति. यथा उदाहरणार्थं चिन्तयामः, मङ्गलं भूयात्, नो चेत् कार्यं सदा सत्यं वदेत् इति वाक्यमस्ति इति चिन्तयतु. सत्यं वदेत्, तर्हि कदा सत्यं वदेत्? तथा किमपि नास्ति, सर्वदा. तर्हि इति विधिवाक्यम् इति वक्तुं शक्नुमः. विहितं विधिवाक्यं सत्यं वदेत् इति. तस्य कालस्य विषये दृढसम्बन्धः नास्ति. यथा लृट् लकारः इति भविष्यत्कालः तथा नास्ति एतस्य. अस्तु, अन्यः प्रश्नः? आह्वयावः इति शब्दः धातुः किम्?
आह्वयावः इति शब्दः धातुः किम्? तर्हि एकवारं तत् शब्दं दर्शयामि। कथं तस्य अन्वेषणं कुर्मः इति यदि स्पष्टं भवति चेत् भवन्तः स्वयमेव अन्वेषणं कर्तुं शक्नुवन्ति। किमस्ति शब्दः? आह्वयावः। आह्वयावः इति। तर्हि अत्र किं किम् अस्ति वदतु एकवारम्। एतद् दृष्ट्वा वयं किं वक्तुं शक्नुमः? उपसर्गः अस्ति अत्र। आम्। उपसर्गः कः? आ उपसर्गः। अन्तिमप्रत्ययः अपि अस्ति, तिङ् प्रत्ययः अस्ति वा? Which pratyay? आवः आवः इति। आवयति आवः वहयति। एक निमिषं। तस्य यदि भवन्तः साक्षात् यदि रूपं पश्यन्ति चेदपि स्पष्टता भवेत्। क्षम्यतां, मम कार्यस्य विषये किञ्चित् आसीत् तत्र। अष्टाध्याय्यां किमपि पदं भवतु, तस्य साक्षात् अत्र अन्वेषणं कर्तुं शक्नुमः। यदा उदाहरणार्थं पठावः इति पश्यन्तु। पठावः इति किं रूपं यदि प्रश्नः आसीत् चेत् किम् इति अत्र पठावः। मध्यम पुरुष। उत्तम पुरुष द्विवचन। I know, but it should have searched here. It used to search. It doesn't do it anymore. I was trying that last night. Oh, really? Yeah. Oh, okay. That's a change. Maybe a temporary glitch. Even forms it could look up earlier. Right. That's exactly what I was trying. Astu. तर्हि आ उपसर्गः sacrifice, eat, consume. Normally what I do is I go on my phone and then I search it with my phone because I can type that on Google. Does that? App मध्ये अस्ति वा? App मध्ये तस्य अष्टाध्याय्य app अपि अस्ति. I don't know if it is searching there. Okay, anyway, so आह्वानः अस्य क्षम्यतां कुत्र गतः? उपसर्गः आवः इति तिङ् प्रत्ययः। मध्ये किं किं भवति? आ वय अनन्तरम् आवः। प्रायः अत्र किं भवति इत्युक्ते वे धातु, वे एच् प्रक्रिया दर्शयामि अत्र। इति चिन्तयतु। वे अस्ति चेत् गुणं भूत्वा वे भवितुम् अर्हति। तर्हि अत्र वे इति दृश्यामः। आम्, एतदस्ति। To I with to challenge to compete to call. अत्र दृश्यते वा? तर्हि अत्र आ उपसर्गः आह्वयति, आह्वयावः। अत्र केवलं हवायः वयावः इति दत्तमस्ति। अत्र आ उपसर्गयुक्तः आह्वयावः इति शब्दः। धातुः अयं धातुः वे इति। अत्र हकार वकार अस्ति। वे, न केवलं हे, न केवलं वे, वे टु कॉल इति। स्पष्टम्?
गौरव महोदय, प्रश्नस्य समाधानं? तर्हि उत्तरं किमित्युक्ते वे धातुः आ उपसर्गयुक्तः, अयं तु उत्तमपुरुषः द्विवचनरूपम् इति वयं जानीमः। तर्हि अहं कथम् इति चिन्तितवान् इति पश्यन्तु एकवारम्। अव्ययाव इति रूपमस्ति, प्रायः आरम्भे प्र आ उप एतादृशः नि निर् एतादृशाः उपसर्गाः इति वयं जानीमः। तर्हि आ इति पृथक् स्थापयतु। तदनन्तरम् अन्ते आवः इति उत्तमपुरुष, एकनिमिषं वदतु। वे उपसर्ग वे कुत्र? is that we उपसर्ग? अस्मिन्नेव पदे वा अन्यत् पदं? न, अन्यपदम्। तस्य एकनिमिषम्, एतस्य निरूपणं समापयामि। आ इति उपसर्ग अत्र इति वयं चिन्तयितुं शक्नुमः खलु, अव्ययाव इति दृष्ट्वा। अव्ययाव इति क्रियापदमस्ति इति प्रथमं ज्ञानं भवतु। एतत् पदं दृष्ट्वा रामवत् इति नामपदं नास्ति, क्रियापदमस्ति इति स्पष्टमस्ति, प्रथमं सोपानम्। क्रियापदमस्ति इति स्पष्टमस्ति चेत् आरम्भिक ये वर्णाः एतादृशाः सन्ति, आ उप निर् निस् एतादृशः, प्र प्रति, ते उपसर्गाः इत्यपि वयं जानीमः। स्पष्टम्? तदनन्तरम् एतद् रूपं दृष्ट्वा वयम् एतदपि अत्र द्रष्टुं शक्नुमः। एतद् रूपं लट् लकार मध्यमपुरुष द्विवचनरूपं खलु, पठामः चलामः एतादृशं, चलावः पठावः एतादृशं। तर्हि एतादृशेषु रूपेषु यथा पठावः खादावः इति अस्ति चेत् अन्ते किमस्ति, आवः आवः इति दृश्यते खलु। स्पष्टं? तर्हि पठावः इत्यत्र किम् अभवत्, पठ् इति धातुः, तदनन्तरम् आवः इति आगतम्। मध्ये अकार अन्यत् अपि अस्ति एकं विकरणप्रत्यय इति, तस्य चिन्ता मास्तु, किन्तु मिलित्वा अन्ते पठावः इति अभवत्। तर्हि पठ आवः इत्यस्य पठावः इति अभवत्, क्षम्यताम्, इति वयं जानीमः। तर्हि अन्ते किमस्ति, आवः। तर्हि अत्रापि आवः इति निष्कासयामि, अव्ययावः इत्यत्र आवः इति निष्कासयामि इत्युक्ते पृथक् करोमि। तर्हि मध्ये किं भवति, वय इति स्पष्टम्? वय इति अस्ति चेत् अन्या एका प्रक्रिया अस्ति, यस्य वयं पठनं न कृतवन्तः। तत्र किं भवति, यकारः प्रायः पूर्वं यदि एकारः अस्ति चेत् तस्य स्थाने आगच्छति, सन्धिकार्यमस्ति, अयं सन्धिकार्यः। उदाहरणार्थं अय इत्यस्य हरे, अस्तु, तर्हि उदाहरणम् अनन्तरं दर्शयामि। यदि अन्ते एकारः अस्ति चेत् तस्य स्थाने यकारः आगच्छति सन्धिकार्यं भूत्वा। तर्हि वय अस्ति चेत् वे इति भवति इति वयम् ऊहां कर्तुं शक्नुमः। एतदस्ति चेत् अहम् अत्र अष्टाध्यायीं दृष्टवान्, वे इति धातुः अस्ति वा न वा, अस्ति एव। सो दिस् प्रोसेस् यु विल् गेट् इट् स्लोलि इन्ट्युइटिव्लि। तर्हि वे इति धातुः, अस्तु। गिरामहोदयायाः अस्याः प्रक्रियायाः विषये कश्चन प्रश्नः अस्ति वा? स्पष्टं वा सर्वं? Spashtam. Astu, agree. So now, so given that, what is going to be the Shabda Rupam for Vidhiling Lakar? तर्हि वे इत्यस्य किम् इति अत्र अष्टाध्याय्यां तु सर्वमस्ति एव। तर्हि एतत् आरम्भे एतत् ज्ञानं यदि अस्ति, वे इति भू आदिगणः अस्ति चेत् भुवादिगणस्य तथैव अयं धातुः परस्मैपदी इत्यपि अस्ति। आह्वयति आह्वयाव एतादृशानि रूपाणि अभवत् खलु। तर्हि तस्य विधिलिङ्गलकारस्य प्रत्ययः कः? स्मरन्ति वा? पठधातुः किं भवति इति वदतु। पठधातुः
पठेत् पठेत् इति परस्मै क्षम्यतां प्रथमपुरुषः खलु पठेत् पठेताम् पठेताम् पठेयुः बहु उत्तमं पठेत् पठेतां पठेयुः अग्रे पठेः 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 अत्र यद्यपि विसर्गः अस्ति तस्य उच्चारणं विसर्गात् पूर्वं कः स्वरः तं दृष्ट्वा तदनुसृत्य तस्य उच्चारणं यद्यपि अत्र विसर्गः पठः भवति किन्तु अत्र एकारः अस्ति तस्मात् कारणात् पठेः यदि अत्र आकारः अस्ति चेत् पठाः इकारः अस्ति चेत् पठीः पूर्वं यत् स्वरं तदनुकूल एव विसर्गस्य उच्चारणं कुत्रचित् तत्रापि अपवादाः सन्ति यथा ऐकारः अस्ति चेत् भिन्नं भवति पठैः तत्र हिकारः भवति अनन्तरं पठैः इति न भवति अस्तु तदनन्तरं पठेतम् पठेतं पठेत तां तं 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 तम् अनन्तरं पठेत तां पठेत सत्यम् अनन्तरं पठेयम् उत्तमं पठेयं पठेव पठेव पठेम इति स्पष्टं तर्हि प्रत्ययाः कः भवति अत्र प्रत्ययः इत्युक्ते किं सफिक्स् सफिक्स् तर्हि सफिक्स् किं वक्तुं शक्नोमि अत्र पठेत् इत्यत्र किं सफिक्स् अस्ति इत् अस्ति इत् पठ इत् इति मिलित्वा किं भवति पठ इत् इति मिलित्वा अत्र पठेत् इति रूपं जातम् क्षम्यताम् इत् न इत् इति चिन्तयतु पठ इत् मिलित्वा पठेत् इति सन्धिकार्यं स्वरसन्धिः अकार इकार मेलेन एकारः इति सन्धिकार्यम् इकार ह्रस्व भवतु वा दीर्घं भवतु उदाहरणार्थं गण इति ग्रुप् गणानाम् ईशः ईशः इत्युक्ते मुख्यः किं भवति अकार इकार मिलित्वा गणेशः तर्हि अत्र ह्रस्वस्तु भवतु वा दीर्घ भवतु अकार इकार मेलनेन एकारः भवति इति सन्धिकार्यं तर्हि अत्र पठेत् अस्ति चेत् अत्र किं भवति पठ इत् तर्हि प्रत्ययः कः अत्र इत् इति प्रत्ययः स्पष्टम् अत्र किं कः प्रत्ययः पठेताम् इत्यत्र किं स्थापयामि अत्र पठ अनन्तरं किम् उत्तमम् उत्तमं पठेताम् इति यदि अन्तिमं फलितरूपं भवति चेत् अत्र किं स्थापयामि इताम् स्पष्टं तथैव अत्र इताम् एतत् पैटर्न् यदि स्पष्टं भवति चेत् सर्वत्र भवन्तः स्वयमेव स्थापयितुं शक्नुवन्ति तस्मात् कारणात् वदन् अस्मि अत्र किम् इयुः स्पष्टम् अत्र विसर्गः अस्ति उच्चारणं कथम् अभवत् इयुः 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 इति न इयुः Is that E or E? इ इकार एव खलु ह्रस्व कः प्रश्नः ह्रस्व वा दीर्घ वा इति वा आम् ह्रस्व एव अस्ति किमर्थं ह्रस्व इति अन्यः भवितुं दीर्घः भवति चेदपि अन्तिमं रूपं समानमेव यद्यपि अत्र इतां स्थापयामि नो चेत् ईतां स्थापयामि अन्तिमं रूपं पठेतामेव इति स्पष्टं वा किन्तु अत्र कस्मांश्चित् कारणात् ह्रस्व एव गृह्णामः किमर्थं ह्रस्व इति अन्या चर्चा अस्ति ह्रस्व एव चिन्तयतु पठ इतां पठेताम् इति रूपं तु स्पष्टं तर्हि अत्र किं भवति वदतु इहि अस्तु अत्र इतम् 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 उत्तमम् उत्तमम् अनन्तरम् अत्र इत् न तु इत् इत् अन्ते अकारः अत्र किं भवति इयम् उत्तमम् अत्र इव इव तथैव अन्तिमम्
इम इम स्पष्टं। तर्हि अत्र इत इताम् इयुः इहि ईतम् इतम् इत इयम् इव इम इति एते विधिलिङ्गलकारस्य प्रत्ययाः परस्मैपदी धातूनां। सर्वेषां परस्मैपदीनाम् इति न, किन्तु बहूनां परस्मैपदधातूनां विधिलिङ्गलकारस्य एते प्रत्ययाः। भवतां सर्वेषां समीपे शब्दमञ्जरी नाम्ना पुस्तकमस्ति खलु? यस्य च बहुवारं वयं पठनं कृतवन्तः, शब्दानां रूपाणि इति। तत्र अयम् एकः कोष्टकमपि अस्ति, कोष्टकमस्ति, अत्र दर्शयामि अहं। मम समीपे यत् अस्ति तत्र पेज् 111 मध्ये अस्ति। प्रायः भवितां समीपे यदस्ति तत्र अन्यत्र भवितुमर्हति। 112 at the end. 112 मध्ये अस्ति वा? शीर्षकः भवान् कः शीर्षकः? शब्दमञ्जर्यां तिङन्तप्रकरणम् इति अस्ति, पेज् 111। नो चेत् 112 इति प्राप्यते वा? तर्हि तत्र पश्यन्तु, अत्र परस्मैपदे धातूनाम् अत्र ईत् इति दत्तम्। ओहो, अस्तु, एकनिमिषम्। ईत् इति दत्तम्। अहं सर्वत्र ईत् भवति वा न वा इति एकनिमिषम् अन्यत्र दर्शयामि। परस्मैपदीनाम् इति अस्ति। तर्हि अस्तु, यद्यपि अत्र ईत् इति दत्तमस्ति, इत् स्थापयतु तत्र न कोऽपि क्लेशः। किमर्थम् अत्र ईत् दत्तम् अस्ति तस्य भिन्नः विषयः अस्ति। तर्हि इत् वा ईत् वा एते प्रत्ययाः इदानीमेव वयं दृष्टवन्तः खलु। अत्र दीर्घ दत्तमस्ति। अत्र everything is not covered here. There are cases where it has to be rasva, there are cases where it is dirgha, but the point is whether it's rasva or dirgha, final form is same. That is clear. So here it is dirgha is given. It should be it for the example that we're looking at, but whether you remember it as dirgha rasva, right now there is no concern there, but these are the pratyayaha, these are the suffixes. Tad sah vishayah spashta va? ईताम् ईयुः ईहि ईतम् ईत ईयम् ईव ईम। एतत् स्पष्टमस्ति चेत् इदानीं गौरङ्ग महोदयस्य कः प्रश्नः? अव्ययाव इत्यस्य किम् इति। तर्हि किं भवति तत्र? आ इति उपसर्गः, वे इति धातुः, तस्य च अनन्तरं मध्ये किञ्चित् अकारः आगच्छति, तस्य चिन्ता इदानीं मास्तु। तर्हि उत्तमपुरुष द्विवचनस्य कः प्रत्ययः? इव। इव खलु। तर्हि अत्र किं स्थापयामि? इव। इव नो चेत् इव किमपि स्थापयतु, तत्र न कोऽपि क्लेशः। अत्र किं भवति? अत्र मध्ये कश्चन अन्यः प्रत्ययः अस्ति, अकार इति विकरणप्रत्ययः, तस्य नाम यथा पठ इत्यस्य पठ इति कृतवान् खलु, धातुः तु पठ, किन्तु अत्र पठ अभवत्, तथैव अत्र एतादृशं कार्यं भवति। तेन किं भवति? आ फे अ मिलित्वा किं भवति? यथा पूर्वम् अहम् उक्तवान्, अव्यय। एतात्र अस्ति खलु, तदेव अत्र सुलभता भवतु इत्यस्मात् कारणात् इत्यदेव चिन्तयतु। आवः इत्यस्य स्थाने इव इति प्रत्ययः, आवः इत्यस्य स्थाने इव इति प्रत्ययः। इव भवति चेत् किं भवति? तदनन्तरम् अ इ मेलनेन एकारः, अव्ययेव इति रूपम्, यथा पठेव। एतत् स्पष्टं चेत् अत्र पश्यन्तु किं भवति अत्र? अव्ययेत, अव्ययेताम्, एतादृशं। वदतु एकवारं। पठेत् इत्यस्य स्थाने किं भवति? अव्ययेत। अव्ययेत्, अव्ययेत्, न तु अव्ययेत, अव्ययेत। अव्ययेताम्, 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 अव्ययेताम्। अग्रे
अवयेयुः अग्रे Ahvaye. Avvayehe. अवयेतम् आवयेत उत्तमम् अग्रे आवयेयम् आवयेव आवयेम तावदेव उत्तमम् उत्तमं तथैव तत्र अत्र अष्टाध्यायमपि पश्यन्ति चेत् विधिलिङ्गलकारस्य एतानि रूपाणि अत्र उपसर्ग नास्ति उपसर्ग स्थापयतु आह्वयेव आह्वयेम यथा भवन्तः एव इदानीम् उक्तवन्तः तावन्ति एव रूपाणि अत्र स्पष्टम् इदानीं गिरामहोदयाः कः प्रश्नः आसीत् उपसर्गविषये Just V is that upasarga? वि इति उपसर्ग Like अस्ति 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 upasarga. 22 उपसर्गाः सन्ति प्रायः तेषां प्रयोगं दृश्यन्ते सर्वत्र अस्तु अन्यः प्रश्नः गृहपाठस्य विषये नास्ति वा सरेम अग्रे तर्हि इदानीं किम् अग्रिमः अध्यायः अस्ति 17 विधिलिङ्गलकारस्य विषये एव गत अध्याये किं जातं गत अध्याये विधिलिङ्गलकारस्य प्रयोगः किन्तु सम्भावनार्थे इति वयं दृष्टवन्तः खलु श्वः किञ्चित् कश्चन कार्यक्रमः भविष्यति तत्र के आगमिष्यन्ति इत्यस्य विषये दम्पती चर्चां कृतवन्तौ इति वयं दृष्टवन्तः भेदः स्पष्टः वा सम्भावनार्थे विध्यर्थे विध्यर्थे इत्युक्ते किम् इति वयं द्रक्ष्यामः किन्तु सम्भावनार्थे इत्युक्ते मे हैपन् तस्मिन् विषये उपयोगं कथं भवति विधिलिङ्गलकारस्य इति वयं दृष्टवन्तः इदानीं किं विध्यर्थे विध्यर्थे इत्युक्ते विधि अर्थे विध्यर्थे मस्ट विधि अर्थे मिलित्वा किं भवति सन्धिकार्यं भूत्वा विध्यर्थे इति विधि अर्थे विध्यर्थे विधि इत्युक्ते किम् प्रक्रिया किन्तु विधि इत्युक्ते तत्र विकल्पाः न सन्ति यदुक्तमस्ति तदेव करणीयं विधिः यथा यज्ञस्य विधिः आरम्भे किञ्चित् कर्तव्यं तदनन्तरम् अग्नौ न इवेंट इति न हिंदी में it used often. सत्यं हिंदी में स्पष्टमस्ति वा तर्हि अत्र पश्यन्तु पठिष्यामः एकवारं कः पठति गोकुल महोदय आरम्भं करोतु वयं मिलित्वा कार्यं कुर्मः एतत् दूरवाणी सम्भाषणम् उच्चैः पठत् विधिलिङ्गलकारः विद्यार्थे विद्यार्थे विद्यर्थे विद्यार्थे विद्यार्थे वरदा हरि ओम शारदा खलु शारदा आम वदतु कः विषयः विशेषः सॉरी कः विशेषः वरदा सर्वं कुशलं भवती कार्यं ह्यस्तनं मेलनं न आगतवती शारदा क्षम्यतां मया अनन्तरः गन्तव्यम् अन्यत्र गन्तव्यम् आपतितं मया अन्यत्र गन्तव्यम् आपतितम् अतः एव न आगतवती मेलने के निर्णयाः स्वीकृताः When I'm reading it fine. When I have to say it, so you're reading it fine in the mind, but saying it slightly different. Integration of your mind and speech.
किन्तु बहु उत्तमं श्रूयते। तत्र कुत्रचित् केचन क्लेशाः उच्चारणदोषाः अथवा भवेयुः, तस्य चिन्ता मास्तु। उच्चैः पठनस्य सरावम् आवश्यकमेव। अग्रे पठतु। Should I read? Yes. वरदा प्रायः सर्वाणि कार्याणि चिन्तितानि उत्तरादित्वानि उत्तरादिदायित्वानि अपि. Technique is very simple. Pronounce every syllable separately. Uttarada tavad. Then mix it. उत्तरदायित्वानि अपि. That's it. निश्चितानि. शारदा भगिनी तस्यै किम् उत्तरदायित्वं दत्तम्? बहु उत्तमं। तर्हि एतावत् पर्यन्तं किम् अभवत् भवानेव वदतु, निरूपणं करोतु। प्रसङ्गः कः अत्र? अत्र दूरवाणी प्रसङ्गः अस्ति। वारदा शारदा इति द्वे महिलाः द्वे महिले। उत्तमं। द्वे महिले। वरदा वदति भवती हेलो इति जातम् अत्र। तदनन्तरं कः विषयः? वरदा वदति किमर्थं भवती किमर्थं मेलनं न आगतवती? पृच्छति। वरदा पृच्छति अत्र। वरदा पृच्छति। शारदा वदति मया अन्यत्र व्यस्त अस्ति इति कारणेन अहं न आगतवती। मेलने के निर्णयाः स्वीकृताः इति पृच्छति। इत्युक्ते किम्? इत्युक्ते निर्णयाः इत्युक्ते डिसिशन्स्। What does yastanam mean? ह्यः इत्युक्ते किम्? ह्यः तनं, ह्यस्तनं विसर्गस्य सकारः भवति। Haya means tomorrow. ह्यः Yesterday. श्वः tomorrow. Shwaha is tomorrow. Tomorrow's will be shwastanam. Yesterday's will be hyastanam. Sir came because of sandhi, right? Satyam. Today's will be adyatanam. Adyatanam. Okay. Adyatanam. Right. Of right now will be idanim tanam. Idanim tanam. Okay. Means of this moment. Tanam is of that time period. Okay. Tari ह्यः tanam ह्यस्तनम. Melanam. Which melanam? Hyastanam melanam. Hyastanam melanam. So why didn't you show up yesterday in the meeting? Satyam. Hyastanam melanam na agatavati. Kimartham? Iti varada prachati sharadam. Spashtam? Spashtam. Tari ke nirnayaः स्वीकृताः इति शारदा पृच्छति। अग्रे किं भवति गोकुल महोदय? प्रायः सर्वाणि कार्याणि चिन्तितानि। चिन्ता इत्युक्ते वरि इति नास्ति सर्वत्र। यथा अहं कदाचित् वदामि खलु चिन्तयन्तु भवन्तः। चिन्तयन्तु इत्युक्ते थिङ्किङ्ग्। सत्यम्। चिन्तयन्तु इत्युक्ते थिङ्किङ्ग्। चिन्तितानि इत्युक्ते थाट्, डिस्कस्ड्। चिन्तितं कार्यं, चिन्तितानि कार्याणि। कानि चिन्तितानि कार्याणि? सर्वाणि। प्रायः। सो यू मिस्ड अ लॉट। तथैव उत्तरदायित्वानि अपि निश्चितानि। निश्चितानि इत्युक्ते
Certain. Decided. Decided. Sorted, decided. कानि निश्चितानि उत्तरदायित्वानि. उत्तरदायित्वम् इत्युक्ते रेस्पान्सिबिलिटीस्. सत्यं सत्यं सत्यं. We can look into what is the dhatu and all that, but responsibilities. उत्तरदायित्वानि अपि निश्चितानि. शारदा भवेत् अत्र टङ्कणदोषः. शारदा दत्तमस्ति, शारदा इति पठन्तु. शारदा किं वदति भगिनी? कस्यै किम् उत्तरदायित्वं दत्तं? दत्तं यत्र आगच्छति तत्र चतुर्थी विभक्ति भवति खलु. धनिकः भिक्षुकाय धनं ददाति. दा धातुः अस्ति चेत् सम्प्रदानं भवति कस्यचित्, तस्य चतुर्थी विभक्तिः. कस्यै उत्तरदायित्वं दत्तं. किम् उत्तरदायित्वं दत्तं कस्यै इति पृच्छति सा. So what responsibility was given? To whom? To whom is chaturthi. Yeah. What is kim? Responsibility uttaradatvam. Given dattam. What responsibility was given to whom? To whom? How do you know it's to whom? Kasyai. Okay. Chaturthi. To who what responsibility were given? And this is feminine. Kasmai will be masculine. Masculine. Both this melanam is mainly women's melanam. Goshti. Na, Mahoday, Uttaradayitwani santi. What are you talking about? You're not a good beginning of the weekend. Kasei kim uttardayitvam dattam. स्पष्टमेतावत्. अत्र बहूनि पदानि क्तप्रत्यान्त. क्तप्रत्यान्त इत्युक्ते भूतकाल सूचयति खलु. पठ धातोः पठितः, गम धातोः गतः. किं सूचयति? भूतकाल सूचयति, कर्मणि प्रयोग अपि सूचयति. विशेषणं कस्यचित् विशेषणमपि. यथा उदाहरणार्थम् अत्र पश्यन्तु. आपतितम्. अन्यत्र गन्तव्यम् आपतितम्. पतधातुः. पतधातुः पतति. पतितः पतितम्. आपतितम्. उपसर्ग उपसर्गः. पतधातुः क्तप्रत्यान्त नपुंसकलिङ्ग आपतितम् इति कृदन्तरूपं विशेषणं. कस्य गन्तव्यम्? आपतितम् इत्युक्ते पतधातु इत्युक्ते किम्? To fall. Something fell, something showed up. Right? वदामः खलु भारतीय प्रान्तिक भाषायामपि. काम आ गया मेरे को. काम सर पे आ पड़ा है. Something landed, some responsibility landed on me. आङ्ग्ल भाषायां वदामः चेत्. तत्र किम् अस्ति? अन्यत्र गन्तव्यम्. अन्यत्र कुत्रचित् गन्तव्यम् इति कार्यम् आपतितम्. गम धातुः तस्य तव्यत् प्रत्ययः गन्तव्यम्. शुड गो. कार्यं कर्तव्यम्. सत्यं वक्तव्यम्. तथा तव्यत् प्रत्ययः अस्ति. एतस्य वयं न पठितवन्तः. तवतु यथा पठितवन्तः खलु वयं. गतः इति रूपाणि गतः पठितः इति स्पष्टम्. तथैव तवतु प्रत्ययः अस्ति चेत् किं भवति? पठितवान्, पठितवती. तादृशम् उदाहरणानि. तथैव गतवान् पुल्लिङ्गे, स्त्रीलिङ्गे पठितवती गतवती इति. तथैव अन्यत् प्रत्ययः अस्ति तव्यत् इति. तस्य किं भवति? केवलं तव्य इत्येव अवशिष्यते. तकारस्य लोपः भवति. यथा अत्रापि ककार नास्ति खलु, केवलं त इत्येव दृश्यते रूपेषु. अत्र तव्यत् इत्यस्य केवलं तव्य इत्येव अवशिष्यते. उदाहरणार्थमस्ति कर्तव्यम्, कार्यं कर्तव्यम्, सत्यं वक्तव्यम्, अन्यत्र कुत्रापि गन्तव्यम्. अत्र गन्तव्यम् इत्यत्र किं भवत्? गम धातुः तव्य प्रत्ययः
मिलित्वा किं भवति? गन्तव्य। गन्तव्य। गम् मकारस्य अनुस्वारः भवति, अनुस्वारस्य तकारस्य पञ्चमवर्णः त त द ध न खलु, तस्मात् गन्तव्य इति भवति। अयं नकारः कथम् आगतः इत्युक्ते अस्य मकारस्य अनुस्वारः भवति आरम्भे, अस्य मकारस्य अनुस्वारः भवति। एतद् नियमं वयं जानीमः खलु, वाक्ये अपि कुत्र विसर्गः, कुत्र मकारः, कुत्र अनुस्वारः इति। आम् यदि अनन्तरं हलन्तो अस्ति, स्वरः नास्ति चेत् अनुस्वारः भवति, स्वरः अस्ति चेत् मकार एव तिष्ठति इति वयं जानीमः। सः एव नियमः अत्रापि, प्रक्रियायां मकारस्य स्थाने अनुस्वारः भवति। सः अनुस्वारः अनन्तरं किं करोति? ओहो, अत्र अस्य पदस्य परपदस्य प्रथमवर्णः तकारः, तर्हि तस्य पञ्चमवर्णः कः? तस्य गणस्य त वर्गस्य त थ द ध न, तस्य अनुस्वारस्य न भवति, गन्तव्य इति भवति। किन्तु अत्र गन्तव्य इत्यस्य अग्रे किं भवति? गन्तव्यम्। किमर्थम् इत्युक्ते कस्य विशेषणमस्ति गन्तव्य इति? अत्र आपतितम्। तथा नास्ति, अत्र तव्यत् प्रत्ययस्य धातुनुगुणं अत्र अकर्मकप्रयोगः अस्ति, तस्मात् कारणात् नपुंसकलिङ्गम् अस्ति। कुत्र गन्तव्यमिति दन्तं नास्ति। उदाहरणार्थं, तत्र स्पष्टतार्थं, यदि अहं वदामि ग्रामः अस्ति, तत्र गन्तव्यः, ग्रामः गन्तव्यः। नगरं गन्तव्य। सत्यं, नगरम् अस्ति चेत् गन्तव्यम्। एतादृशं। यदि ग्रामः नगरम् एतादृशं किमपि न वदामि, कर्मणः उल्लेखः एव न करोमि, उल्लेखमेव न करोमि, तर्हि सर्वदा नपुंसकलिङ्गः भवति। कर्म अस्ति चेत् कर्मणः रूपं दृष्ट्वा इत्यस्य परिवर्तनं, कर्म नास्ति चेत् सर्वत्र एकवचन नपुंसकलिङ्गस्य प्रयोगः भवति इत्येव चिन्तयतु। इदानीं भावे प्रयोगः इति वक्तुं शक्नुमः। अस्तु, तर्हि अत्रापि तव्यत् प्रत्ययः, गम् धातुः तव्यप्रत्ययः, गन्तव्यम्। मया अन्यत्र गन्तव्यम् इति कार्यम् आपतितम्। अत्र तप्रत्ययान्तः, पत् धातुः इडागमः, पतित आ उपसर्गः, नपुंसकलिङ्ग आपतितम्। स्पष्टम्? पत् धातुः इडागमः, तप्रत्ययः, पतित, नपुंसकलिङ्गरूपं पतितम्, आ उपसर्गयुक्तः आपतितम्। अत्र किं भवति? न आगतवती, नागतवती। अत्र कः प्रत्ययः आगतवती इत्यत्र? आ उपसर्गः, सत्यम्। आगतवती किं रूपम् इति? तवतु प्रत्यय। तवतु प्रत्यय। सत्यं, तवतु प्रत्ययः स्त्रीलिङ्गरूपं, गम् धातुः। उत्तमम्। मेलने के के निर्णयाः स्वीकृताः। अत्र किं? स्वी इति उपसर्गः इति चिन्तयतु। उपसर्ग एव नास्ति, उपसर्गवत्। स्वीकृताः, कृ धातुः तप्रत्ययः, कृतः, किन्तु अत्र निर्णयाः बहुवचन, तस्मात् कारणात् कृताः, स्वीकृताः, तप्रत्ययान्तरूपम्। स्पष्टं वा? अग्रे कार्याणि चिन्तितानि, चिन्तित, चिन्तितं, चिन्तितानि, तप्रत्ययान्तरूपम्। इडागमः, चिन्त धातुः, चिन्त धातुः इडागमः, तप्रत्ययः, चिन्तित, चिन्तितं, चिन्तितानि। स्पष्टम्? स्पष्टम्। अग्रे उत्तरदायित्वानि अपि निश्चितानि। निस् उपसर्गः, चिय धातुः, चिय चयने, यथा चयनं, चितः, चितं, निश्चितं, निश्चितानि। चिय धातुः रूपाणि जानन्ति वा भवन्तः? चयनम् इति ची अस्ति चेत् चयनम् इत्युक्ते
चूस् तथैव ची धातोः सामान्यतया चूस् इति आङ्ग्लभाषायाम् अस्ति अत्रैव आगतः चयनं करोतु select yeah. सत्यं सत्यं So मूलतः तो ची और Chip. चिन् ची इति धातुः तत्र धातुपाठे ची इति दत्तमस्ति एतादृशं धातुपाठे अस्ति तत्र तस्य किञ्चित् नास्ति इत्यस्य अन्यत् प्रयोजनमस्ति यथा डुक्रै इति दत्तमस्ति खलु तथा एव तत्र ची धातुः चयनं तस्य तप्रत्ययान्तरूपं चित्तं चित्तः चित्तम् इति त आगच्छति अनन्तरं तस्मात् पूर्णात् निस् इति उपसर्गः सकारस्य श भवति निश्चितम् इति भवति तर्हि धातुः कः ची धातुः चिनोति चिनोति इति दृष्टवन्तः खलु चिनोति इति चिनोति चयनं एतादृशानि रूपाणि भवन्ति तस्य च निश्चितं निश्चितानि I think you should start to kind of identify dhatus in all these and its form. Yep. Pratyanta vadatu. I agree. Krishna. Yeah, I do agree. अनन्तरं शारदा पृच्छति भगिनी कस्य किम् उत्तरदायित्वं दत्तम् इति एतावत् पृष्ठभूमिका अस्माकं विषयः अग्रे वन्दना महोदय पठतु वरदा सभाकार्यं नलिनी पश्येत् तस्याः साहाय्यार्थं तिस्रः भवेयुः अतिथीनां व्यवस्थां रेवती निर्वहेत् गङ्गा तस्याः साहाय्यं कुर्यात् लतिका शुभा च पानजलं वितरेतां कार्यक्रम संचालनं लक्ष्मीः कुर्यात् बहु उत्तमम् उत्तमम् उच्चारणं च बहुत्र सर्वत्र उत्तमम् उच्चारणं च अत्र किं भवति वरदा वदति वरदा ह्यस्तनमेलने गतवती मेलनं गतवती खलु सा जानाति के निर्णयाः स्वीकृताः कस्य उत्तरदायित्वं किं कस्याः उत्तरदायित्वं किम् इति सा जानाति यदा शारदा पृच्छति कस्यै किम् उत्तरदायित्वं दत्तं तदा वरदा निरूपयति वदति किं किं वदति नलिनी सभाकार्यं पश्येत् पश्येत् इति किं रूपं विधिलिङ्गलकाररूपम् ईत् ईत् इति रूपं खलु पश्य ईत् पश्येत् पश्यति पश्येत् विधिलिङ्ग तर्हि कः अर्थः नलिनी सभाकार्यं पश्येत् पश्येत् इत्युक्ते किम् to see so Nalini should see what sabhakarya but to see means what over here Oversee. oversee uttamam she should Nalini should oversee sabhakaryam tarhi atra should iti vadamah na tu may Nalini may oversee doesn't work when you are planning Nalini should. So vidhi ityukte should. I think that's a better translation. Nalini should oversee sabhakaryam. Or will oversee. Will be bhavishyat kala. Bhavishyat kala. Angla bhashayam that kind of also emphasizes the requirement in more stronger terms. Right, but exactly. I think must see. Nalini must oversee. Must oversee. Okay. Should is still a softer. Must is more emphatic, right? So vidhilingal lakar is more closer to must. Should, must, but we take everything. We don't distinguish between should and must normally, at least in normal usage and definitely not in Sanskritam. There is no such distinction. Tarhi Nalini sabha karyam pashyet. Spashtam artha spashtam? स्पष्टम् अग्रिमे वाक्ये किं भवति तस्याः साहाय्यार्थं तिस्रः भवेयुः
भूधातुः लट्लकार प्रथमपुरुष एकवचनरूपं भवति, सत्यं भवति, वर्षा भवति तथैव। अत्र भवति भवतः भवन्ति इति लट्लकाररूपं। विधिलिङ्गलकारे भवेत्, वदतु। भवेताम् and भवेयुः। उत्तमं। प्रथमपुरुष बहुवचन विधिलिङ्गलकाररूपं भूधातोः भवेयुः। तर्हि किं सूचयति भवेयुः इति रूपं? बहुवचनं सूचयति, विधिलिङ्गलकार च सूचयति, प्रथमपुरुषः च सूचयति। प्रथमपुरुषं च। सत्यं। तिस्रः, तिस्रः इत्युक्ते किम्? कः लिङ्गः तिस्रः इत्यस्य? स्त्रीलिङ्ग। पुल्लिङ्गे किं भवति? त्रयः। उत्तमं। नपुंसकलिङ्गे? त्रीणि। बहु उत्तमं, बहु उत्तमं। त्रयः, तिस्रः, त्रीणि। तिस्रः भवेयुः। किमर्थं? साहाय्यार्थं। साहाय्यार्थम् इत्युक्ते टु हेल्प्। कस्याः साहाय्यार्थं? तस्याः। कस्याः? नलिनी। संस्कृतभाषायां नलिन्याः। उत्तमं। नलिन्याः, नद्याः, नदीनद्याः, नलिनी, नलिन्याः। नलिन्याः साहाय्यार्थं तिस्रः भवेयुः। स्पष्टः? अग्रिमे वाक्ये निर्वहेत्। वह धातुः वहति। वह धातु इत्युक्ते क्यारी, बोझा, ओढ़ना। हिंदी भाषायां तो ओढ़ना यहीं से आया हो। वह का ही ऊढ़ होता है। वहति, वहेत्। निर उपसर्गः। निर उपसर्गेण वह धातोः विधिलिंग प्रथम पुरुष एकवचनरूपं निर्वहेत्। निर्वहनं प्रायः अन्यत्रापि भवद्भिः श्रुतम् इति मन्ये। निर्वहति, निर्वहनम्। I think the bus companies in Maharashtra were called as Maharashtra. Nirvahan used to come there. Nirvahan is to transport. Nirvahan Mahamandal or something it was. I forgot the name. Kintu वह धातु वह, स्मरति वा? किम? Nirvahini. Nirvahini is carrier. Yeah. वह धातु. Very well used. I see. That's also there. Good. Vah is carry. Vahini, carrier. Nirvahini, also carrier, but with little emphasis. Nirvahet. Rupam spashtam. Kah dhatuh? Vah dhatuh. Vahati. Tasya cha rupam vahet. Nirvahet. Nirvahet ityukte kim kah artha? Carry out. Must carry out. Must carry out. Nirvahet. Should carry out. Must carry out. Ka रेवती। तर्हि रेवती निर्वहेत्। किं निर्वहेत्? अतिथीनां व्यवस्थां। निर्वहेत् इति क्रियापदं खलु, तिङन्तरूपं, क्रियापदरूपं। यद्यपि विधिलिङ्गलकाररूपम् अस्ति, क्रियापदमस्ति, तस्य कर्म भवितुम् अर्हति। वह धातुः प्रायः सकर्मकः। तत्र कर्म किं निर्वहेत्? व्यवस्थां निर्वहेत्। द्वितीयान्तम् आकारान्त लतावत् पदं। लतां व्यवस्था, व्यवस्थां द्वितीया विभक्ति रूपं व्यवस्थां निर्वहेत्। कस्य व्यवस्थां? अतिथीनां। षष्ठी बहुवचन। अतिथिः, अतिथि, अतिथयः। कविहिवत्। कविः, कवि, कवयः। अतिथिः, अतिथि, अतिथयः। प्रथमा विभक्ति। षष्ठी विभक्त्यां किं भवति? अतिथेः, अतिथोः, अतिथीनां। कविः, कवोः, कवीनां। स्मरन्ति सर्वे? कवि इत्यस्यैव। कविः प्रथमा विभक्ति, कवि, कवयः। षष्ठी विभक्ति
कवेः कवेः कवोः कवोः कवीनाम् कवीनां। तथैव अत्र कविः इत्यस्य स्थाने अतिथिः। रूपाणि समानानि, इकारान्तपदं पुल्लिङ्गपदम्। अर्थः स्पष्टः? स्पष्टः। तर्हि धातुः स्पष्टः खलु? अस्माकं विषये तु अस्ति निर्वहेत् इत्यत्र किं रूपं? निर् उपसर्गः वः धातुः इत् अनन्तरं मध्ये अकारः किञ्चित् अस्ति, तस्य चिन्ता मास्तु। अन्ते इत् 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 ईत् किमपि चिन्तयतु। निर्वहेत् इति भवति रूपम्। अग्रे कुर्यात्। कुर्यात् किं रूपं? करोति कुर्यात्। अयं धातुः भिन्नगणे अस्ति, क्रियादिगणे अस्ति, प्रायः अष्टमगणः। तत्र कुर्यात् इति भवति। मङ्गलं कुर्यात्। कुर्यात् सदा मङ्गलम् इति स्मृतं वा भवद्भिः? प्रथमपुरुष। सत्यं, प्रथमपुरुष एकवचन विधिलिङ्गलकाररूपम्। मम बाल्यकाले यत्र कुत्रापि महाराष्ट्रप्रान्ते विवाहः भवति खलु, यस्य गृहे विवाहः अस्ति तस्य गृहस्य बहिः सर्वत्र प्रारम्भे एतद् लिखितवन्तः, कुर्यात् सदा मङ्गलम् इति। कुर्यात् सदा मङ्गलम् इति लिखितमस्ति चेत् तस्मिन् गृहे विवाहकार्यम् इति सर्वैः ज्ञातव्यम्। तर्हि कुर्यात् इत्युक्ते प्रथमपुरुष विधिलिङ्ग एकवचन। करोति कुर्यात् कुरु धातुः। कुरु धातुः करोति इति लट्लकार रूपं, तस्य च कुर्यात् इति विधिलिङ्गलकाररूपम्। किमर्थम् एतादृशम् इत्युक्ते गतकक्षायां यत् तस्मात् पूर्वम् अहं निरूपितवान् खलु, क्रो धातुः भिन्नगणे अस्ति, अष्टमे गणे, अष्टमगणस्य धातुः। क्रियादिगणस्य अत्र न, एतत् अष्टमगणस्य क्रो धातुः। करोति अकरोत् कुर्यात् विधिलिङ्गलकाररूपं। कुर्यात् कुर्यातां कुर्युः एतादृशानि रूपाणि। तर्हि किं कुर्यात्? वदतु। So on page 108 it says krin that. Page 108 of the same book? Yeah. So krin dhatu. Is it kr or krin? I am not. Dukre karane. So when you say the dhatu, is it kr? Dhatu is kru. Its entry is dukre in the dhatu part. Okay. Because there is do means something, ya means something. Okay. These are footnotes. The ya means it appears in two forms, just to give you an idea. Parasmai asti, atmanepadi api asti, ya asti ityasmat karanat. Okay. We didn't have writing, right, earlier. Everything was maukiki. It was oral tradition. So when the dhatu was defined, you had to compact a lot of knowledge in this. Right now we have writing and hyperlinks and these websites, and you can say Ubhayapadi, Sakarmaka, Anita Bhidadi. We could not have said all of that. So Dukrainkaran, a lot of things are compacted here. Ya means it comes in both forms. Parasmai Atmane. Yatha chiya iti uktavan khalu. Ante yakara drishyate khalu atra. Chiya iti pashyantu. Ayamapi. चिया चयने उभयपदी। या अस्तित्व यहाँ नहीं रखो, वहां से कॉस्को से मत लो, यहाँ से मैं यहाँ क्यों रखी हुई है, यहाँ से गिर जाएगी। Sorry. Relax. किमर्थं क्लेशः भवति? शान्ततया स्त्री शक्ति सा उत्तरदायित्वं ददाति। अस्तु, स्पष्टं वा? डुक्रै इति किमिति महोदय? कृ धातुः। तर्हि अत्र यत्र कुत्र अन्ते यकार दृश्यते तत्र उभयपदिना, यथा अत्र पश्यन्तु।
डुक्रीय उभयपदी तस्य प्रयोजनमस्ति प्रत्येकस्य कस्य किं प्रयोजनमिति अन्यः गाढविषयः अनन्तरं द्रक्ष्यामः कदाचित् तर्हि डुक्रै इति धातुपाठे दत्तमस्ति धातुः तु साक्षात् कुरु एव व्यवहारे अस्माकं व्यवहारस्य विषये कुरु इत्येव चिन्तयन्तु तस्य विधिलिङ्गलकाररूपं कुर्यात् स्पष्टं तर्हि कुर्यात् साहाय्यं कुर्यात् कः का अत्र कः इति न पृच्छामः का इत्येव पृच्छामः का कुर्यात् साहाय्यं गङ्गा कस्याः साहाय्यं वदतु रेवत्याः उत्तमं रेवती नदी नद्याः रेवत्याः साहाय्यं कुर्यात् का कुर्यात् गङ्गा अग्रे उत्तमम् अग्रिमे वितरेताम् अत्र वि उपसर्गः तरति इति श्रुतं खलु तरति अत्र तृ इति धातुः अस्ति तस्य तर् भवति धातुपाठे तृ इति अस्ति तृ धातुः प्लवनतरणयोः टु क्रॉस टु फ्लोट एंड टु स्विम तरति इति भवति तस्य च विधिलिङ्गलकाररूपं तरेत् इति भवति तत्र उपसर्गः वि स्थापयतु वितरेत् तस्य द्विवचनरूपं वितरेताम् वितरेताम् स्पष्टं तर्हि वि उपसर्गेण अस्य अर्थः भिन्नः जातः केवलं तरेताम् मीन्स् वाट् फ्लोट वितरेताम् मीन्स् डिस्ट्रिब्यूशन वितरकः वितरणः इति श्रुतं वा वितरकः इस् डिस्ट्रिब्यूटर you might have seen this fine print even in our Maharashtra or Hindi places bottom there will be V avitarakah kah vitaranam karoti vitaretam kim vitaretam tari dhatu sah eva this is kind of interesting sah eva dhatuh taretam iti kim bhavati floating just float in a river taretam वि उपसर्गेण वितरेतां डिस्ट्रीब्यूट भिन्नार्थः भवति तथा So what's the dhatu in this? तृ धातु तृ एतद् वयं जानीमः खलु तरति इति जानीमः तरति शोकं तरति पाप्मानं तरणं फ्लोटिंग दिस वे नो राइट तरति सः तरति संसारसागरं तरति यः तारयति कः तारयति सः कृष्ण तारयति तारणं करोति सः सत्यं तरति सः एव धातु तृ धातु अत्र दीर्घऋकारः ऋ ऋषि ऋकार अस्ति खलु तस्य दीर्घत्वम् अस्ति अत्र देयर आर टू लूप्स हियर तृ धातुः न तु केवलं तृ धातुः दीर्घऋकारः तकारः दीर्घऋकारः अत्र आहत्य किं भवति इत्युक्ते तकारः दीर्घऋकारः मिलित्वा तृ धातु I am not able to get that. I think there has to be cap here on top. नहीं आ रहा है. I have to check what is that font. Mostly it is I here. अस्तु तर्हि क्लियर् समय जाता इदानीं तर्हि वितरेताम् इति किं वितरेताम् पानजलं वितरेताम् के लतिका शुभा द्वे महिले ते किं कुरुताम् पानजलं वितरेताम् पानजलम् इत्युक्ते खाना पीना नहीं सिर्फ पीना है इधर जलम पीने का जलम ड्रिंक पान जलम वितरेताम ड्रिंकिंग वाटर में भी ड्रिंकिंग वाटर पान जलम
अनन्तरं कुर्यात्. किं कुर्यात्? सञ्चालनं. सञ्चालनं इस् Organization. conducting, I think. Conducting the whole program. emceeing probably. Yep. Just Karyakrama Sanchalanam. Karyakrama Sanchalanam. Conducting of the program is to be done by whom? Lakshmihi. Ayam Vishesha Rupam. Lakshmihi. Dirghapi asti, visargapi asti. Kintu namapadam. Nadivat nasti. Nadihi iti nasti खलु. लक्ष्मीः इति प्रथम एकवचनरूपे अपि विसर्गः अस्ति विशेषरूपम्. मतिः इकारः ह्रस्वः खलु. मतिः भवति. नदी दीर्घ भवति. अत्र किं भवति? लक्ष्मीः. अत्र दीर्घ अपि अस्ति विसर्ग अपि अस्ति. किमर्थं? सा लक्ष्मीः खलु. तत्र सर्वं भवतु तत्र. लक्ष्मीः कुर्यात्. किं कुर्यात्? कार्यक्रमसञ्चालनं कुर्यात्. स्पष्टं? तर्हि एतत् स्पष्टम् अस्ति चेत् अन्यत्र तादृशानि रूपाणि गायेत, लिखेत, आह्वयेत, जानीयुः, सूचयेत, गायेत्. तर्हि रूपं दृष्ट्वा तत्र कः धातुः इत्यस्य चिन्तनं भवतु. उपसर्गः अस्ति वा? अन्ते प्रत्ययः कः अस्ति? पुरुषः कः? वचनं किं? लिङ्गस्य तु विषयः नास्ति. क्रियापदं खलु. लिङ्गानुसारं क्रियापदस्य परिवर्तनं न भवति. केवलं पुरुषानुगुणं, वचनानुगुणं, लकारानुगुणं. कुत्र उपसर्गः अस्ति इत्यपि पश्यन्तु. स्पष्टं? तर्हि अत्रत्य अभ्यासान् गृहपाठरूपेण कुर्वन्तु. समापयामः. गिरा महोदय अन्तिमां प्रार्थनां करोतु. ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते. ॐ शान्ति शान्ति शान्तिः. हरिः ॐ श्रीगुरुभ्यो नमः. हरिः ॐ. नमः सर्वेभ्यः. धन्यवादाः. पुनर्मिलामः. धन्यवाद. धन्यवाद.